अथ चतुर्विंशतितत्त्वोत्पत्तिप्रकारम् वक्ष्यामः ब्रह्माश्रया सत्वरजस्तमो गुणात्मिका मायास्ति तत आकाशः सम्भृतः आकाु वास्तेज तेजस आपहा अद्य पृथिवी एषा पंच तत्वा मध्ये आकाशस्त्त् श्रोत्रेन्द्रियं सम्भृतम् वायोः सात्त्विकांशात् त्वगिन्द्रियं सम्भृतम् अग्नेस्सात्त्विकांशात् चक्षुरिन्द्रियं सम्भृतं जलस्य सात्त्विकां रसनेन्द्रियं संभृतम् पृथिव्याः सात्विकांशात् घ्राणेन्द्रियं संभृतम् एतेषां पञ्चतत्त्वानां समष्टिसात्विकांशात् मनोबुद्ध्यहङ्कारचित्तान्तःकरणानि सम्भृतानि कल्पात्मकं मनः निश्चयात्मिका बुद्धिः अहङ्कर्ताहङ्कृतिः चिन्तनकर्त्रर्चित्तम् मनसो देवता चन्द्रमाः बुद्धेर्ब्रह्मा अहङ्कारस्य रुद्रः तस्य वासुदेवः एतेषां पञ्चतत्त्वानां मध्ये आकाशस्य राजसांशात् वागीन्द्रियं सम्भृतं वायो राजसांशात् पाणीन्द्रियं सम्भृतं बह्नेराजसांशात् पादेन्द्रियं सम्भृतम् जलस्य राजसांशात् कुदेन्द्रियं सम्भृतम् पृथिव्या राजसांशात् उपस्थेन्द्रियं सम्भृतम् एतेषां समष्टिराजसांशात् पञ्चप्राणाः सम्भृताः एतेषां पञ्चतत्त्वानां तामसांशात् पञ्चीकृतपञ्चतत्त्वानि भवन्ति पञ्चीकरणं कथमिति चेत् एतेषां पञ्चमहाभूतानां तामसांशस्वरूपम् एकमेकं भूतम् भज्य एककर्द पृथक्तूषि व्यवस्था अपरमपरम चतुर्ध विभज्य स्वाद भिनेशु स्वभागतुष्टय संयोजन भवति एतेभ्यः पञ्चीकृतपञ्चमहाभूतेभ्यः स्थूरशरीरम् भवति एवम् पिण्डब्रह्माण्डयोरैक्यम् सम्भूतम् स्थूरशरीराभिमानी जीवनामकं ब्रह्मप्रतिबिम्बं भवति

उपाधि भेदात् जीवेश्वर भेद दृष्टि यावत् पर्यंतं तिष्ठति तावत् पर्यंतं जन्म मरणादि रूप संसारो न निवर्तते तस्मात् कारणात् न जीवेश्वर योहो भेद ननु साहङ्कारस्य किञ्चिज्ञस्य जीवस्य निरहङ्कारस्य सर्वज्ञस्य ईश्वरस्य तत्त्वमसीति महावाक्यात् कथम् अभेदबुद्धिः स्यात् उभयोर्विरुद्धधर्माक्रान्तत्वात् इति चेत् स्थूरसूक्ष्मशरीराभिमानी त्वम् पदवाच्यार्थः उपाधिभिनिर्मुक्तम् समाधिदशासम्पन्नम् शुद्धम् चैतन्यम् त्वम् पदलक्ष्यार्थः एवं तत्पदवाच्यार्थः उपाधिशून्यम शुद्ध चैतन्यम तत्पदलक्ष्यार्थः एवञ्च जीवेश्वरयोः चैतन्यरूपेण अभेदे बाधका भावः एवञ्च वेदान्तवाक्यैः सद्गुरुपदेशेन च सर्वेष्वपि भूतेषु ईर्षां ब्रह्मबुद्धिः उत्पन्ना ते जीवन्मुक्ता भवन्ति